श्री सूर्याष्टकम् यस्योदयेनाब्जवनम् प्रसन्नम् प्रीतो भवत्या सुरथांगवर्गः गावो मृगसम्मुदिताश्चरन्ति मातण्डमाकाशमणिं तमीडे आसाः समस्ता मुदिता भवन्ति गाढं तमो दौर्विजहाति विश्वत् ग्राम्या जनाः कर्मणि संप्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकार रवं द्विजेन्द्राः कुर्वन्ति कुत्रापि च वेदपाठं पन्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्राः सतीस्थैरथवा वयस्यैः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे सीता तदेहा मनुजाः प्रसन्नाः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रसन्ना मार्तण्डमाकाशमणिं तमीडे येनैः कामोऽस्मिककार्यजातम् देवातिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्तण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदेवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ द्रष्टिपुरोगतो यो मार्तण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः इति सूर्याष्टकं सम्पूर्णम् श्री सूर्याष्टकं यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्या सुरथांगवर्गः गावो मृगसम्मुदिताश्चरन्ति मातण्डमाकाशमणिं तमीडे आसाः समस्ता मुदिता भवन्ति गाढं तमो दौर्विजहाति विश्वत् ग्राम्या जनाः कर्मणि संप्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकार रवं द्विजेन्द्राः कुर्वन्ति कुत्रापि च वेदपाठं पन्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे
देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्राः सतीस्थैरथवा वयस्यैः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे सीता तदेहा मनुजाः प्रसन्नाः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रसन्ना मार्तण्डमाकाशमणिं तमीडे येनैः कामोऽस्मिककार्यजातम् देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्तण्डमाकाशमणिं तमीडे ब्रह्मेशहर्यादिसमस्तदेवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ द्रष्टिपुरो गतो यो मार्तण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः इति सूर्याष्टकं सम्पूर्णम् श्री सूर्याष्टकं यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्यासुरथाङ्गवर्गः गावो मृगसम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमो दौर्विजहाति विश्वत् ग्राम्या जनाः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्राः कुर्वन्ति कुत्रापि च वेदपाठं पन्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्राः सतीस्थैरथवा वयस्यैः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे सीता तदेहा मनुजाः प्रसन्नाः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रसन्ना मार्तण्डमाकाशमणिं तमीडे येनैः कामोऽस्मिककार्यजातम्
देवादि संतोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्तण्डमाकाशमणिं तमीदे ब्रह्मेशहर्यादि समस्त देवाः श्रुताहिनो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरो गतो यो मार्तण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः इति सूर्याष्टकं सम्पूर्णम्। श्री सूर्याष्टकं यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्यासुरथाङ्गवर्गः गावो मृगासम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आसाः समस्ता मुदिता भवन्ति गाढं तमो द्यौर्विजहाति विश्वत् ग्राम्या जनाः कर्मणि संप्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्राः कुर्वन्ति कुत्रापि च वेदपाठं पन्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्राः सतीस्थैरथवा वयस्यैः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे सीतार्तदेहामनुजाः प्रसन्नाः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रसन्ना मार्तण्डमाकाशमणिं तमीडे येनैः कामोऽस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्तण्डमाकाशमणिं तमीडे ब्रह्मेशहर्यादि समस्तदेवाः श्रुताहिनो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरो गतो यो मार्तण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः इति सूर्याष्टकं सम्पूर्णम्। श्री सूर्याष्टकं यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्यासुरथाङ्गवर्गः
गावो मृगा सम्मुदिता चरन्ति मातण्डमाकाशमणिं तमीडे आसाः समस्ता मुदिता भवन्ति गाढं तमो देवोर्विजहाति विश्वत् ग्राम्या जनाः कर्मणि संप्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकार रवं द्विजेन्द्राः कुर्वन्ति कुत्रापि च वेदपाठं पन्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्राः सतीस्थैरथवा वयस्यैः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे सीता तदेहा मनुजाः प्रसन्नाः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रसन्ना मार्तण्डमाकाशमणिं तमीडे येनैः कामोऽस्मिककार्यजातम् देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्तण्डमाकाशमणिं तमीडे ब्रह्मेशहर्यादिसमस्तदेवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ द्रष्टिपुरो गतो यो मार्तण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः इति सूर्याष्टकं सम्पूर्णम् श्री सूर्याष्टकं यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्यासुरथाङ्गवर्गः गावो मृगा सम्मुदिताश्चरन्ति मातण्डमाकाशमणिं तमीडे आसाः समस्ता मुदिता भवन्ति गाढं तमो देवोर्विजहाति विश्वत् ग्राम्या जनाः कर्मणि संप्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकार रवं द्विजेन्द्राः कुर्वन्ति कुत्रापि च वेदपाठं पन्था मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या
मार्तण्डमाकाशमणिं तमीडे छात्राः सतीस्थैरथवा वयस्यैः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे सीता तदेहामनुजाः प्रसन्नाः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रसन्ना मार्तण्डमाकाशमणिं तमीडे येनैः कामोऽस्मिककार्यजातम् देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्तण्डमाकाशमणिं तमीडे ब्रह्मेशहर्यादिसमस्तदेवाः श्रुताहिनो चाक्षुषगोचरास्ते साक्षादसौ द्रष्टिपुरो गतो यो मार्तण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः इति सूर्याष्टकं सम्पूर्णम्। श्री सूर्याष्टकं यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्या सुरथाङ्गवर्गः गावो मृगसम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमो द्यौर्विजहाति विश्वत् ग्राम्या जनाः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्राः कुर्वन्ति कुत्रापि च वेदपाठं पन्थामुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्राः सतीस्थैरथवा वयस्यैः सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे सीता तदेहामनुजाः प्रसन्नाः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रसन्ना मार्तण्डमाकाशमणिं तमीडे येनैः कामोऽस्मिककार्यजातम् देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्तण्डमाकाशमणिं तमीडे ब्रह्मेशहर्यादिसमस्तदेवाः
श्रुताहीनो चाक्षुष गोचरास्ते साक्षादसौ दृष्टिपुरोगतो यो मार्तण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः इति सूर्याष्टकं सम्पूर्णम्। जो साधक विद्या प्राप्ति की कामना लेकर के इस स्तोत्र का पाठ करता है, भगवान सूर्य देव की कृपा से उसकी बुद्धि कुशाग्र होती है तथा जो साधक जो भी मनोकामना लेकर के इस स्तोत्र का 21 दिवस तक नित्य पाठ करता है, भगवान सूर्य उसके संपूर्ण कार्यों को सिद्ध करते हैं। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।